काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका। एता विद्या महेशानि महाविद्या प्रकीर्तिता। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका। एता विद्या महेशानि महाविद्या प्रकीर्तिता। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका।